श्रीगुरुभ्यो नमः। स्वागतं सर्वेभ्यः। पूर्वस्मिन् पाठे अस्माभिः प्रतीयमानं पुनरन्यदेव इत्येषा कारिका दृष्टा। तत्र प्रसिद्धावयवातिरिक्तं लावण्यमिव, नाम अङ्गनासु लावण्यमिव सः प्रतीयमानः विभाति इति अस्माभिः पठितम्। इत्यस्य तात्पर्यं किम्? प्रतीयमानात् वाच्यात् प्रतीयमानः सर्वथा भिन्न एव इति। एतस्य उदाहरणानि अग्रे आनन्दवर्धनाचार्यः दर्शयिष्यति। प्रथमतया भवति वाच्यार्थे विधिरूपे प्रतीयमानः प्रतिषेधरूपः इति। जानन्ति भवन्तः, विधिः प्रतिषेधः इति विरुद्धं भवति परस्परं। तत्र वाच्यः विधिरूपः भवति चेत् प्रतीयमानः तद्विरुद्धतया प्रतिषेधरूपः भवेत् कदाचित्। अनेन किं सिद्ध्यति? वाच्याद् भिन्नता प्रतीयमानस्य सिद्ध्यति। एतस्य उदाहरणप्रस्तुतेः पूर्वम् आनन्दवर्धनाचार्यः वृत्तौ किञ्चित् एवं लिखितवान्। तथा हि आद्यस्तावत् प्रभेदः वाच्याद् दूरं विभेदवान्। केवलं वस्तुध्वनिः इति यदस्ति तदेव वाच्यात् अत्यन्तं भेदं भजते, अत्यन्तं भिन्नं भवति। किमु वक्तव्यं रसध्वनेः विषये इति तत्र तात्पर्यं। यतोहि रसस्तु वाच्यः एव न भवति, वस्तुध्वनिः एव वाच्यात् तथा दूरे भवति, अत्यन्तं विलक्षणं भवति इत्युक्ते अन्यस्य विषये किं वक्तव्यम्? अतः अग्रे उदाहरणानि दर्शयिष्यति। स हि कदाचित् वाच्ये विधिरूपे प्रतिषेधरूपः, वाच्यार्थे विधिरूपे प्रतीयमानः प्रतिषेधरूपः भवति। तस्य उदाहरणमस्ति भ्रमधार्मिकविस्रब्धः स शुनकोद्य मारितस्तेन गोदावरी नदीकूललतागहनवासिना द्रप्तसिंहेन। अस्य अन्वयः भवति, हे धार्मिक विस्रब्धः भव। स शुनकः अद्य तेन गोदावरी नदीकूललतागहनवासिना द्रप्तसिंहेन मारितः। हे धार्मिक इत्युक्ते धर्मात्मा, यः धर्मम् आचरति। विस्रब्धः भव, विश्वस्तः। विस्रब्धः नाम विश्वस्तः इत्युक्ते विश्वासः यस्य अस्ति। विश्वासः अस्ति चेत् चिन्ता न भवति, अतः निश्चिन्तः भव इति तात्पर्यम्। निश्चिन्तः सन् भ्रम इत्युक्ते अट, सर्वत्रापि अटतु। सः नाम पूर्वं यः भवतः पुष्पावचये भीषयति स्म, भषणं कुर्वन् भीषयति स्म शुनकः, सः शुनकः नाम क्षुद्रः श्वा यः अस्ति, सः मारितः। गोदावरी तीरकुञ्जवासिना, गोदावरी नाम्न्याः नद्याः कूले तीरे यः लतागहनः अस्ति, लतामण्डपः अस्ति, बह्व्यः लताः यत्र सन्ति, लतानां गहनः नाम अरण्यं, लतानाम् अरण्यं नाम निबिडमित्यर्थः। लतागहनः वर्तते, तत्र वासिना, तत्र वसति कश्चन सिंहः, द्रप्तसिंहः, मत्तसिंहः, क्रूरः सिंहः। तेन तादृश उग्रसिंहेन सः मारितः। कः? शुनकः। यः शुनकः तस्य धार्मिकस्य पुष्पावचये अन्तरायम् उत्पादयति स्म, विघ्नम् उत्पादयति स्म, सः मारितः। अतः भवान् भयं मा अनुभवतु, निश्चिन्तः सन् पुष्पावचयादिकार्यं करोतु इति अर्थः। अत्र गोदावरी नद्याः तीरे रमणीयः लताकुञ्जः आसीत्, यत्र पूजार्हाणां फलपुष्पाणां समृद्धिः आसीत्। तत्र कुञ्जस्य, लताकुञ्जस्य सान्द्रतया नीरवतया च काचित् पुंश्चली स्व उपनायकेन सह मिलति स्म तत्र। किन्तु
तत्रैव केनापि धर्मात्मना देवपूजानिमित्तं पत्रं पुष्पं चेतुम् आगमनम् आरब्धम्। अनेन किं जातं? तस्याः कार्यस्य विघ्नः जातः। लतागहनस्य विरलत्वं स्व उपपतिना सह प्रणये विघ्नं सम्भाव्य तं विघ्नं निवारयितुं सा एकां युक्तिम् अचिन्तयत्। अयं ब्राह्मणः कुक्कुरेभ्यः बिभेति। कुक्कुरः नाम शुनकः इत्यर्थः। यदा अयं शुनः एव बिभेति तदा गोदावरीतीरे सिंहसद्भावं कदाचित् जानीयात्। तदा च अवश्यमेव तत्र नागच्छेत्। यतोहि सिंहः शुनकादपि महाबलः भवति। यः शुनकादेव बिभेति सः सिंहात् कथं न बिभेति? अतः अस्मै सिंहसद्भावस्य बोधः कारयितव्यः इति विचिन्त्य सा इमां युक्तिं कृत्वा एवं वदति। हे धार्मिक, निश्चिन्तः भूत्वा भ्रमतु, पुष्पावचयं वा करोतु, कापि भीतिर्नास्ति। यस्मात् शुनः बिभ्यत् भवान् भ्रमणं करोति स्म, स खलु श्वः अद्य आसन्ने एव निवसता गोदावरीतीरवासिना प्रचण्डेन सिंहेन व्यापादितः, मारितः। इदानीं वाच्यार्थं पश्यामः। भ्रम इति क्रियापदं लोट्लकारे अस्ति, विध्यर्थस्य सूचकमस्ति। किन्तु अत्र विधिः नियोगे आज्ञायां वा नास्ति। धार्मिकस्य भ्रमणं तत्र स्वतः सिद्धम् इति तस्मात् कारणात् सा तं भ्रमितुं न आदिशति, अपि तु तस्य भ्रमणविधौ कुक्कुरभयरूपं भ्रमणप्रतिषेधकं तत्त्वम् अभावबोधनद्वारा करोति। अतः अत्र विधिः प्रतिषेधाभावरूपः, प्रतिप्रसवरूपः वा वर्तते। अतः अत्र प्रैषातिसर्गप्राप्तकालेषु कृत्याश्चेति इति पाणिनीयसूत्रेण अतिसर्गे प्राप्तकाले वा लोट् वर्तते। एवं भ्रम इति विधिः मा भ्रम इति निषेधो वा उभावपि विधिनिषेधौ युगपदेव वाच्यौ भवतः इति न वक्तव्यम्। यतोहि भ्रम इति विध्यर्थं बोधयित्वा विरतव्यापारा अभिधा निषेधरूपम् अर्थं बोधयितुं न प्रवर्तते। किमर्थं तथा इत्युक्ते विशेष्यं नाभिधा गच्छेत् क्षीणशक्तिर्विशेषणे इति न्यायः अस्ति। या अभिधा वृत्तिः, अभिधा व्यापारः विशेष्यं बोधयति, सः तत्रैव विरमति, सः व्यापारः पुनः विशेषणं बोधयितुं न शक्नोति। नैव विशेषणं बोधयति, पुनः विशेष्यं प्रति गन्तुं न शक्नोति। विशेष्यं नाभिधा गच्छेत् इति अस्ति। विशेषणं बोधयति अभिधा, परन्तु विशेष्यं प्रति गन्तुं न शक्नोति। विशेषणबोधने एव तस्याः शक्तिः विरमति। किञ्च साक्षात् सङ्केतितं योऽर्थमभिधत्ते स वाचकः इति काव्यप्रकाशीय सूत्रानुसारेणापि अभिधा साक्षात् सङ्केतितमेव अर्थं बोधयति। निषेधार्थश्च न अत्र सङ्केतितः अस्मिन् पद्ये। अतः कथम् अत्र अभिधा प्रवर्तते? नास्ति, न प्रवर्तते अभिधा। अतः व्यञ्जनायाः एव अत्र प्रवृत्तिरस्ति। मा भ्रम इति निषेधार्थस्य तेन व्यञ्जनाव्यापारेणैव प्रतीतिः भवति। असौ एव व्यङ्ग्यार्थः। वाच्यार्थः कः भवति? भ्रम इति विधिः। व्यङ्ग्यार्थः कः भवति? मा भ्रम इति निषेधः इति उभावपि विरुद्धौ। यदि एकस्मिन्नेव पद्ये वस्तुरूपः भ्रम इति वाच्यः अर्थः, वस्तुरूपः मा भ्रम इति व्यङ्ग्यार्थश्च विधिनिषेधरूपौ परस्परं विरुद्धौ, तथा का वार्ता रसादि अर्थस्य एकरूपतायाः? कथमपि तद् न सम्भवति इत्यर्थः। एवम् अस्मिन् पद्ये
वाच्यार्थे विधिरूपे प्रतीयमानः निषेधरूपः भवति इत्यस्य एतत् उदाहरणं वर्तते।